यद्यमपराशरभाण्डमुख्याः यत्सेवया गुणगणाढ्यमपत्यमाहुः तं पूर्णसद्गुणतरं करुणामताब्धिं नारायणं कुलपतिं शरणं व्रजेम। निर्मत्य उग्रपपार्णवेदिजमनोपीष्टं दिशामेति यस्सम्यक् ज्ञापयितुं करेण रसन्मन्थानं मन्येन च रम्यं दामदतन्मनीशरजतग्रामश्रयोरङ्कृतिः हनुमन्तेश्वरभक्तिबन्धनवशः प्रीतोऽस्तु कष्टप्रभुः। पापावली पाणनपट्वपाङ्गः श्रीपाणे पद्माञ्चितजानुजङ्कः गोपालकालकृपया स्वयन्नः श्रीपाण्डुरङ्गो भवतु प्रसन्नः। नरसिंहोऽखिलाज्ञानमतध्वान्तदिवाकरः जयत्यन्तसज्ञानसुखशक्तिपयोनिधिः कल्याणात्मतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। अभ्रमं मङ्गलहितम् अजडं विबलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहं। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमस्मरणात् भवेत्। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां क्रमधेनवे। आपादमौलिपर्यन्तं गुरूणाम् आकृतिमस्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः।